श्रीसुन्दरकाण्डः प्रथमः सर्गः। येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः। आपादे पक्षिसङ्घानां पक्षिराज इव व्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा। पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे। प्रविशन्नभ्रजालानि निष्पदंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमामिव दृश्यते। प्लवमानं तुदं दृष्ट्वा प्लवकं त्वरितं तदा ववृषुस्तत्र पुष्पाणि देवगन्धर्वचारणाः। तदापनहितं सूर्य प्लवन्तं वानरेश्वरं शिशेवे च तदा वायु रामकार्यार्थसिद्धये। ऋषयस्तुष्टुश्चैनं प्लवमानं विहाय सा जगुञ्च देवगन्धर्व प्रशंसन्तो वनौकसम्। नागाश्च तुष्टुर्यक्षा रक्षांसि विविधानि च प्रेष्ये सर्वे कपिवरं सहस्राविगतक्लमम्। तस्मिन् प्लवकशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्ति चिन्तयामास सागरः। साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षत।